Start. श्रीगुरुभ्यो नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। इषुभिः श्रीभगवानुवाच श्रीभगवानुवाच ततस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजिष्टमः स्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यं मास्मगमः पार्थ नैतत् वैयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः। Parantapa. Here no Parantapaha. Okay, Parantapa. ओके मैम। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदनः। इषुभिः प्रतियोत्स्याहि Here, पूज here no Madhusudanaha. In the first shloka we had got Madhusudanaha. Here only Madhusudana. ओके मैम। कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् सुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गदीयः यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा जिजीविषामः हे वस्थिता प्रमुखे धर्तराष्ट्राः। Yane Vahatva na is forgotten. Okay. यानेव हत्वा न जिजीविषामः ते वस्थिता प्रमुखे धार्तराष्ट्राः। Very good. कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं। न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेश गुडाकेशः परन्तपः। Once again, Eva Muktva. Again. एवमुक्त्वा ऋषिकेश गुडाकेशः Eva Muktva Rushikesham. एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः। न योत्स इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये त्वं Wait. Senayorubhayormadhye. सेनयोरुभयोर्मध्ये Vishidanta. विषीदन्तमिदं वचः। Very good. Abhyan. So Yes, nicely ma'am. you said. Okay, keep practicing. Okay, ma'am.